नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परिजाय च नमो मध्यमाय वटोजने च नमो दिव्ये च गणपतये च नमः सुताय च श्रीनाय च नमो गुरुभ्याय च हनन्याय च नमो कृष्णवे च प्रमृताय च नमो भूताय च प्रहिताय च नमो निषण्डिने च जुधिमते च नमस्तेक्षे च जुधिने च नमः स्वायुधाय च सुदन्वने च नमः स्कृत्याय च पक्षाय च नमः कात्याय च दीप्याय च नमः सूर्याय च सहस्राय च आद्याय च वैशन्ताय च नमः पूज्याय च भक्ष्याय च नमो वर्ष्याय च भक्ष्याय च नमो वेद्याय च विद्युत्याय च प्रियाय च कप्याय च नमो वाक्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः संगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे भगाय च दूरे भगाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च नमस्तेभ्याय च सूर्याय च नमः भार्याय च भार्याय च नमः प्रकरणाय चोत्तरणाय च नमः आचार्याय च राज्याय च नमः शिष्याय च दैन्याय च नमः सुदत्याय च प्रभाग्याय च नमः हिरण्याय च प्रवत्साय च नमः किंचिनाय दक्षयणाय च नमः कपर्दिने च पुलस्तये च नमो रोष्याय च कुल्याय च नमः कल्प्याय च गेह्याय च नमः काक्षाय च कस्मरेष्ठाय च नमो नभयाय च निवेश्याय च नमः सौम्याय च रजस्याय च नमः सुष्ट्याय च हरित्याय च नमो लोभ्याय च लभ्याय च नमः पूर्याय च सूर्याय च नमः कन्याय च पर्णसद्याय च प्रमाणाय च विघ्नते च नमः आख्यते च प्रख्यते च नमः